भवद्भ्यः सर्वेभ्यः सुस्वागतम् अभिनन्दनम्। अद्य वयं संस्कृतविषये किञ्चित् वार्ता कुर्मः। भारते प्रतिवर्षं श्रावणपूर्णिमा महोत्सवः इति परिपाल्यते। अस्मिन् अवसरे संस्कृतदिवसः अपि आचर्यते। अस्मिन् वर्षे 9 दिनाङ्कः अगस्ट् मासस्य रक्षाबन्धनेन सह संस्कृतदिवसः अथवा विश्वसंस्कृतदिवसः आचर्यते। संस्कृतः अनेकानां भाषाणां भारतीयभाषाणां जननी इति मन्यमानः अस्ति। प्राचीनस्य शास्त्रीयभाषायाः संस्कृतस्य कृते समर्पितः वार्षिकोत्सवः अस्ति। हिन्दुमासस्य श्रावणमासस्य पूर्णिमादिने प्रायः अगस्ट् मासे आचर्यते। श्रावणी पूर्णिमा अथवा रक्षाबन्धन ऋषीणां स्मरणपूजनसमर्पणोत्सवः इति मन्यते। ऋषिः एव संस्कृतसाहित्यस्य मूलस्रोतः। अतः श्रावणी पूर्णिमा ऋषिपर्वः संस्कृतदिवसः इति नाम्ना आचर्यते। राज्य जिल्ला ग्रामीणस्तरयोः संस्कृतदिवसानाम् आयोजनं भवति। अस्मिन् अवसरे संस्कृतकविसम्मेलनं, लेखगोष्ठीः, छात्राणां भाषणश्लोकपाठप्रतियोगितायाम् इत्यादीनाम् आयोजनं भवति, यस्य माध्यमेन संस्कृतछात्राः, कवयः, साहित्यकाराः च समुचितं मञ्चं प्राप्नुवन्ति। अयं दिवसः संस्कृतस्य समृद्धं सांस्कृतिकम् ऐतिहासिकं च महत्त्वं प्रकाशयति। शैक्षिककार्यक्रमैः, संगोष्ठीभिः, विविधैः सांस्कृतिकैः क्रियाकलापैः च तस्य संरक्षणं पुनरुत्थानं च प्रवर्धयति। संस्कृतदिवसस्य उत्सवः भारते, विश्वे च साहित्ये, दर्शने, आध्यात्मिकधरोहरेषु च अस्याः भाषायाः गहनप्रभावस्य स्मरणं भवति। संस्कृतं न केवलं भाषा अस्ति, अपि तु उच्चबुद्धिविज्ञानसंस्कृतेः, साहित्यस्य, धर्मस्य अनेकानां च माध्यमं यद् अस्मान् उत्तमजीवनस्य मार्गं प्रकाशयित्वा उत्सवम् आचरति। संस्कृतं सर्वभाषाणां जननी अस्ति। इयं प्राचीनतमा भाषा अस्ति। इतिहासकाराः वदन्ति यत् प्राचीनाः आर्याः अस्याः भाषायाः व्यवहारं कुर्वन्ति स्म। परम्परा च एषा देवभाषा इति मन्यते। श्लोके गीर्वाणी भारती इति शब्दाः एतत् सूचयन्ति। संस्कृतेन रचितानि सर्वाणि ग्रन्थानि सुन्दराणि सन्ति, मधुराणि सन्ति, जीवने प्रकाशयति। भारतस्य रामायणं, महाभारतं, वेद, पुराण, उपनिषत् इत्यादयः अनेके धार्मिकाः ग्रन्थाः, साहित्याः संस्कृतेः एव लिखिताः सन्ति। कालिदास, माघ, भवभूतिः, दण्डी इत्यादयः बहवः महाकविः संस्कृतेन कृतीनां रचनां कृत्वा अस्माकं सांस्कृतिकविरासतां समृद्धं कृतवन्तः सन्ति। एतेषु पुस्तकेषु भावनात्मकस्य आनन्दस्य विशालता प्रकाशिता भवति। संस्कृतदिवससम्बन्धम्, इतिहासं, महत्त्वं च केचन रोचकतथ्यानि च जानीमः। संस्कृतदिवसस्य इतिहासः उत्सवः भारतसर्वकारेण 1979 वर्षे आरब्धः। तस्य मुख्य उद्देश्यं संस्कृतभाषायाः विषये जनानां मध्ये जागरूकतां प्रसारयितुं, तस्याः महत्त्वं स्थापयित्वा तस्य पुनरुत्थानम् आसीत्। संस्कृतं सर्वभारतीयभाषाणां जननी इति मन्यते इति कारणतः एषः निर्णयः कृतः। अस्मिन् दिने सर्वकारेण संस्कृतभाषायाः प्रचारार्थं बहूनि योजनाः अपि आरब्धाः। यथा संस्कृतस्य महत्त्वं, भाषामाताः संस्कृतं हिन्दी, मराठी, बङ्ग्ला, गुजराती इत्यादीनां बहूनां भारतीयभाषाणां माता इति मन्यते। अस्य व्याकरणं, शब्दावली च अतीव समृद्धा अस्ति, यस्य प्रभावः एतेषु सर्वेषु भाषासु स्पष्टतया दृश्यते। ज्ञानविज्ञानस्य भण्डारः अस्माकं सर्वे प्राचीनग्रन्थाः, वेद, उपनिषत्, पुराण, रामायण, महाभारत इत्यादयः संस्कृते लिखिताः सन्ति। आयुर्वेद, ज्योतिषः, गणितः, खगोलशास्त्रः इत्यादीनां विषयाणां प्राचीनज्ञानमपि संस्कृते वर्तते। वैज्ञानिकभाषाः, संस्कृतस्य वैज्ञानिकसंरचना, व्याकरणं च विश्वस्य समीचीनं भाषासु अन्यतमं करोति। तस्य नियमान् तस्मिन् शब्दानाम् उच्चारणार्थयोः भ्रमः न भवति। संगणक प्रोग्राम
इत्यस्यापि आदर्शभाषा इति मन्यते। विश्वस्य प्राचीनतमा भाषा संस्कृतभाषा विश्वस्य प्राचीनतमासु भाषासु अन्यतमा इति मन्यते। अस्य लिखितसाक्ष्यं 500-300 वर्षाणाम् अधिकं पुरातनम् इति अस्ति मन्यते। अद्यत्वेपि भाष्यते कर्णाटकदेशे स्थितः मट्टूर् ग्रामः अद्यत्वेपि सर्वे संस्कृतभाषायां वदन्ति, तत्र वार्तालापं कुर्वन्ति। अयं ग्रामः संस्कृतस्य पुनरुत्थानाय अद्भुतम् उदाहरणम् अस्ति। यूनेस्को मान्यता प्रददाति। यूनेस्को संस्थायाः संस्कृतं विश्वस्य शुद्धतमा समृद्धतमा वैज्ञानिकभाषा च इति मान्यतां दत्तवती अस्ति। संवादः उच्चारणं च संस्कृते उच्चारणस्य लेखनस्य च गहना सम्बन्धः अस्ति। यथा लिखितं तथैव आचर्यते, अतः तस्मिन् उच्चारणदोषः नास्ति। किमर्थम् इत्युक्ते अत्र उच्चारणदोषः नास्ति इत्युक्ते यथा लिखामः तथैव पठामः, अन्यत् लिखितम् अन्यत् भाषणम् इति नास्ति। अत्र संस्कृतं प्राचीना भारत आर्यभाषा इति, तथा च सा अनेकानां भारतीयभाषाणां जननी इति अपि मन्यते। अन्येषु शब्देषु देववाणी देवभाषा इति अपि कथ्यते। संस्कृतदिवसः अस्माकं सांस्कृतिकैर्मूलैः सह सम्बद्धतां प्राप्तुम् अस्याः महाभाषायाः वैभवं पुनः स्थापयितुं च अवसरं प्रददाति। अधुना न केवलं देशे अपि तु विदेशेषु अपि संस्कृत उत्सवः महता उत्साहेन आचर्यते। अस्मिन् केन्द्रराज्यसर्वकारयोः योगदानम् अपि उल्लेखनीयम् अस्ति। सर्वेभ्यो नमो नमः। ओम्।